नमो नमो विरूपेभ्यो विश्वरूपेभ्य च वो नमो नमः विश्वरूपेभ्य सबो नमो नमो निकांगिरा एको देमादे दस्काराणां पदये नमो नमो श्रीकायभ्यो देवाकोदभ्यो पुरुषाणां पदये नमो नमो श्रीमद्भ्यो नक्तञ्चलभ्यो विक्रङ्गानां पदये नमः नमः श्रीगिरे गिरिचराय कुलुञ्चानां पदये नमो नमः गोमद्भ्यो धन्वायभ्यो सबो नमो नमः आधन्वानेभ्यः प्रतिरधानेभ्यः सबो नमो नमः आयुधोदभ्यः सबो नमो नमः विश्वेदद्भावदेभ्यः सबो नमो नमः स्वभ्यो धागद्भ्यः सबो नमो नमः आप्यादिनेभ्यो विद्यन्तेभ्यः सबो नमो नमः उगणाभ्यः उदेभ्यः सबो नमो गणेभ्यो गणपतिभ्यः सबो नमो व्रातेभ्यो व्रातपतिभ्यः सबो नमो कृषेभ्यो कृषपतिभ्यः सबो नमो विरूपेभ्यो विश्वरूपेभ्यः सबो नमो नमः सेनाभ्यः सेनानिभ्यः सबो नमो दशभ्यो अर्धेभ्यः सबो नमो नमः किद्रभ्यः संगयित्रिभ्यः सबो नमो मातृभ्यो अर्भकेभ्यः सबो नमो नमः